अथ श्री प्रदोष अष्टक स्तोत्रम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रह्म्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तुः, सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। ये नार्चयन्ति गिरिशं समये प्रदोषे, ये नार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य, कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्तैहेव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं, गौरीनिवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमविवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतबल्लकी शतमुखो, वेणुं दधत पद्मजस्। तालो निद्रकरो रमा भगवती, गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवा समन्ता स्थिताः, सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य, विद्याधरामरववाप्सरसां गणाश्च। येन्ये त्रिलोकनिलयाः सह भूतवर्गाः, प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव, पूज्योऽध्यनान्ये हरिपद्मजाध्याः। तस्मिन् महेशे विधिने यमाने, सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः, प्रतिग्रहैर्वयो निन्ये न दानाद्यै सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी, दद्योषपरिहार्थाय शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रह्म्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तुः, सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। ये नार्चयन्ति गिरिशं समये प्रदोषे, ये नार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य, कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्तैहेव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं, गौरीनिवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमविवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतबल्लकी शतमुखो, वेणुं दधत पद्मजस्।
तालो निद्र करो रमा भगवती गीयप्रयोगान्विता विष्णु सान्द्र मृदंगवादन पटुर देवा समन्ता स्थिताः सेवन्ते तमनुप्रदोष समये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरववाप्सरसां गणाश्च येन्ये त्रिलोकनिलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽध्यनान्ये हरिपद्मजाध्याः तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यै सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी दद्योष परिहार्थायं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रह्म्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तुः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीनिवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमविवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतबल्लकी शतमुखो वेणुं दधत पद्मजस् तालो निद्र करो रमा भगवती गीयप्रयोगान्विता विष्णु सान्द्र मृदंगवादन पटुर देवा समन्ता स्थिताः सेवन्ते तमनुप्रदोष समये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरववाप्सरसां गणाश्च येन्ये त्रिलोकनिलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽध्यनान्ये हरिपद्मजाध्याः तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यै सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी दद्योष परिहार्थायं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि
सारं ब्रह्म्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तुः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहेव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीनिवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमविवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतबल्लकी शतमुखो वेणुं दधत पद्मजस्। तालो निद्रकरो रमा भगवती गीयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवा समन्ता स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरखसिद्धसाध्य विद्याधरामरववाप्सरसां गणाश्च। येन्ये त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽध्यनान्ये हरिपद्मजाध्याः। तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यै सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी दद्योषपरिहार्थाय शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रह्म्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तुः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहेव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीनिवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमविवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतबल्लकी शतमुखो वेणुं दधत पद्मजस्। तालो निद्रकरो रमा भगवती गीयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवा
देवा समन्ता स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरववाप्सरसां गणाश्च येन्ये त्रिलोकनिलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽध्यनान्ये हरिपद्मजाध्याः तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यै सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी दद्योषपरिहार्थायं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रह्म्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तुः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा ये नार्चयन्ति गिरिशं समये प्रदोषे ये नार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तयैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीनिवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमविवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतबल्लकी शतमुखो वेणुं दधत पद्मजस्तालो निद्रकरो रमा भगवती गीयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवा समन्ता स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरववाप्सरसां गणाश्च येन्ये त्रिलोकनिलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽध्यनान्ये हरिपद्मजाध्याः तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यै सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी दद्योषपरिहार्थायं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रह्म्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तुः
सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। ये नार्चयन्ति गिरिशं समये प्रदोषे, ये नार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्तैहेव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं, गौरीनिवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमविवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतबल्लकी शतमुखो, वेणुं दधत पद्मजस्। तालो निद्रकरो रमा भगवती, गीयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवा समन्ता स्थिताः। सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरखसिद्धसाध्य, विद्याधरामरववाप्तसरसां गणाश्च। येन्ये त्रिलोकनिलयाः सह भूतवर्गाः, प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव, पूज्योऽध्यनान्ये हरिपद्मजाध्याः। तस्मिन् महेशे विधिने यमाने, सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः, प्रतिग्रहैर्वयो निन्ये न दानाद्यै सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी, दद्योष परिहार्थायं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रह्म्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तुः, सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। ये नार्चयन्ति गिरिशं समये प्रदोषे, ये नार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्तैहेव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं, गौरीनिवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमविवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतबल्लकी शतमुखो, वेणुं दधत पद्मजस्। तालो निद्रकरो रमा भगवती, गीयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवा समन्ता स्थिताः। सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्।
गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरववाप्तसरसां गणाश्च येन्ये त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽध्यनान्ये हरिपद्मजाध्याः। तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यै सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी दद्योष परिहार्थाय शरणं यातु शङ्करम्।